ओम श्री परमात्मने नमः श्रीमद् भगवत गीता अथ चतुर्थो अध्यायः श्री भगवानुवाच इमौ विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत् एवं परम्परा प्राप्तम् राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप स एवायम् मया तेद्योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति अर्जुन उवाच अपरम भवतो जन्म पर जन्म विवस्व कथम तीयाद प्रोक्तवानिति श्री भगवाच बहूनी मे व्यतीता जन्मा तब वेद सर्वाणी नौ वेद पर अजूपन्न भूता भूतावी प्रकृतिं स्वामिष्ठा संभवाम यात्म या। या। यदा यदा धर्मिर्भवती भारत अभ्युत्थान धर्म से परित्राणाय साधूना विनाशा चुष्कृता धर्म संस्था संभवा युगे, युगे जन्म कर्म च मे दिव्यो वेति तत्व त्यक्त पुनर्जन्म नैति मामेति सूर्जुन वीतराग भय क्रोधा मन्मया मुश्रिता वह ज्ञान तपसा पूता मद भाव ये यथा प्रपद्यन्ते भजा्य हम मम वर्तमान वर्तन्ते मनुष्या

न मां कर्माणि लिम्पन्ति न मे कर्मफलिस्पिहा इति मायोभिजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव पूर्वै पूर्वतरं कृतम् किं किङ्कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोद्धव्यम् बोद्धव्यञ्च विकर्मणः अकर्मणश्च बो गहना कर्मणो गतिः कर्मण्यकर्मयः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृ यस्य सर्वे समारम्भा कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणन्तमाहुः पण्डितं बुधाः त्यक्त्वा त्यक्त्वा कर्म फला संगन नित्य तृप्तो निराश्रय कर्मण्य प्रवृत्तो नैव किंचित करोति सः निराशिर्यत चित्तात्मा त्यक्त्व सर्व केवलं कर्म कुर्वन्नाप्नोति किल विषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रम् प्रविलीयते ब्रह्मापण ब्रह्म हवीर्ब्रह्मानौ ब्रह्मणा ब्रह्म तेन ग्रह्म कर्म सधिना दिवरे योगि परुपासते ब्रह्मानावरे ये नोपचुवती श्रोत्रादीनीन्द्रियाणि अन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयायन्नन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्य यज्ञास्तपो यज्ञा परे स्वाध्याय ज्ञान यज्ञास्त यत यतय अपाने जुहुवति प्राणं प्राणे पानं तथा परे प्राणापानगति गति रुद्वा प्राणायाम परायणाः अपरे प्राणान् प्राणा जुह्वति सर्वेऽपि एते यज्ञविदो यज्ञ सपितकल्मषाः यज्ञशिष्टामृतभुजो यान्ति ब्रह्मसनातनम् नायल्लोकोस्त यज्ञश्च कूतोन्यः कुरु सत्तम एवं बहुविधायत्या यज्ञा बीतता मुखे कर्मजान विधितान सर्वान एवं ज्ञात्वा विमोक्षसे श्रेया द्रव्यमयाद्यज्ञा ज्ञान परंतप सर्वं कर्मखिलं पार्थ ज्ञाने परिसमाप्यते तुधि प्रणिपाते न पिप्रश्न से उपदेक्ष ते ज्ञान ज्ञानी न तस्तत्वर्शिन युनर्मोहि पांडव एन भूतान्यशेषे न नश्यशात्मन मयि अपि चेदसि पापेभ्य सर्वेभ्य पापकृतमः सर्वं ज्ञानप्लवेनैव बृजिनं संतरिष्यसि एथै धावसि समिद्धो निर्भस्मसात् कुरते अर्जुन ज्ञानाग्नि सर्वकर्माणि तथा नहि हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत् स्वयं योगसंसिद्धकालेनात्मनि विन्दति श्रद्धावाल्लभते ज्ञानं तत्परसंयतेन्द्रियः ज्यालल्लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अद्यश्चाश्रद्दधानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसंभूतं रिष्टं ज्ञानासिनात्मनः चित्वैनं संशयै योगं आतिष्ठो तिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायाय योग शास्त्रे श्री कृष्णार्जुन संवादे ज्ञान नाम चतुर्थो अध्यायः